उदयगिरिमुपेतम् भास्करम् पद्महस्तम् सकलभुवननेत्रम् नूत्नरत्नोपमेयम् तिमिरिकरिमृगेन्द्रम् बोधकम् पद्मिनीनाम् सुरवरमभिवन्द्यम् सुन्दरम् विश्वमूर्तिम् ॐ शिखायाम् भास्कराय नमः ललाटे सूर्याय नमः भ्रूमध्ये भानवे नमः कर्णयो दिवाकराय नमः नासिकायाम् भानवे नमः नेत्रायो सवित्रे नमः मुखे भास्कराय नमः ओष्ठयो पर्जन्याय नमः पादयो प्रभाकराय नमः ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः ॐ हंसां हंसीं हंसूं हंसैं हंसौः हंसः ॐ सत्यतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा पूर्वदिग्भागे स्थितिरूपककारणाय मां रक्षतु ॐ ब्रह्मतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा ॐ तारकब्रह्मरूपाय परयन्त्र परतन्त्र परमन्त्र सर्वोपद्रवनाशनार्थम् दक्षिणदिग्भागे मां रक्षतु ॐ विष्णुतेजोज्ज्वलज्वालामालिने मणिकुम्भाय हुं फट् स्वाहा